श्री शिवाष्टोत्तर शतनाम स्तोत्र। ओम श्री कंठो वरदः शर्व आशुतोष उमापतिः दयानिधिर्महादेवो भवो भवहरो हरः मदनारिस्त्रिनयनः शंकरः सुकविः शिवः विभुः प्रभुर्वृषरथो विवेकी विशदो वशी ललाटाक्षः कालकालः शरण्यश्चन्द्रशेखरः पुरारातिः स्त्रितहितो देवदेवः सदाशिवः शान्तः उग्रः समः श्रेष्ठो भूतेशो भव्यविग्रहः परमेशः परानन्दः परिपूर्णः पदप्रदः मधुरो महितः शम्भुर गिरीशो गिरिशो मृडः अजः पिनाके प्रवरः प्रबलः प्रमथाधिपः मानदः पंचवदनो दशबाहुर्दिगंबरः शूली कपाली सुमुखो मृगपाणिर्जटाधरः शाश्वतोऽति महास्वामी गिरिधन्वा गुरुत्तमः रुद्रो जयप्रदो जेता भुजगाभूषणो व्ययः पुराणः पुण्डरीकाक्ष प्रियः प्रणव उद्धवः कर्पूरगौरः सुतपाः सामतुष्टः प्रजापतिः महाव्रतः सुरमणिः सत्यसन्धो विनायकः अन्धकारातिरजितः सदोदारो निरञ्जनः दीनबन्धुर्दक्षहन्ता विरागो नीललोहितः सेव्यः साक्षीकृति नेता उदासीनः सतां गतिः माता पिता सखा भरता सकलाधिनिवारकः बहुरूपो वेदसारो विद्यानाथ शिवाय नः नरमित्रो नरवधिर निरविद्यो निरामयः मोक्षप्रदमिदं नाम्नां शम्भोरष्टोत्तरं शतम्। ओम श्रीकंठो वरदः शर्व आशुतोष उमापतिः दयानिधिर्महादेवो भवो भवहरो हरः मदनारिस्त्रिनयनः शंकरः सुकविः शिवः विभुः प्रभुर्वृषरथो विवेकी विशदो वशी ललाटाक्षः कालकालः शरण्यश्चन्द्रशेखरः पुरारातिः स्त्रितहितो देवदेवः सदाशिवः शान्तः उग्रः समः श्रेष्ठो भूतेशो भव्यविग्रहः परमेशः परानन्दः परिपूर्णः पदप्रदः मधुरो महितः शम्भुर गिरीशो गिरिशो मृडः अजः पिनाके प्रवरः प्रबलः प्रमथाधिपः मानदः पंचवदनो दशबाहुर्दिगंबरः शूली कपाली सुमुखो मृगपाणिर्जटाधरः शाश्वतोऽति महास्वामी गिरिधन्वा गुरुत्तमः रुद्रो जयप्रदो जेता भुजगाभूषणो व्ययः पुराणः पुण्डरीकाक्ष प्रियः प्रणव उद्धवः कर्पूरगौरः सुतपाः सामतुष्टः प्रजापतिः महाव्रतः सुरमणिः सत्यसन्धो विनायकः अन्धकारातिरजितः सदोदारो निरञ्जनः दीनबन्धुर्दक्षहन्ता विरागो नीललोहितः सेव्यः साक्षीकृति नेता उदासीनः सतां गतिः माता पिता सखा भरता सकलाधिनिवारकः बहुरूपो वेदसारो विद्यानाथ शिवाय नः नरमित्रो नरवधिर निरविद्यो निरामयः मोक्षप्रदमिदं नाम्नां शम्भोरष्टोत्तरं शतम्। ओम श्रीकंठो वरदः शर्व आशुतोष उमापतिः दयानिधिर्महादेवो भवो भवहरो हरः मदनारिस्त्रिनयनः शंकरः सुकविः शिवः विभुः प्रभुर्वृषरथो विवेकी विशदो वशी ललाटाक्षः कालकालः शरण्यश्चन्द्रशेखरः पुरारातिः स्त्रितहितो
देवदेवः सदाशिवः शान्तः उग्रः समः श्रेष्ठो भूतेशो भव्यविग्रहः परमेशः परानन्दः परिपूर्णः पदप्रदः मधुरो महितः शम्भुर गिरीशो गिरिशो मृडः अजः पिनाके प्रवरः प्रबलः प्रमथाधिपः मानदः पञ्चवदनो दशबाहुर्दिगम्बरः शूली कपाली सुमुखो मृगपाणिर्जटाधरः शाश्वतोऽतिमहास्वामी गिरिधन्वा गुरुत्तमः रुद्रो जयप्रदो जेता भुजगाभूषणो व्ययः पुराणः पुण्डरीकाक्ष प्रियः प्रणव उद्धवः कर्पूरगौरः सुतपाः सामतुष्टः प्रजापतिः महाव्रतः सुरमणिः सत्यसन्धो विनायकः अन्धकारातिरजितः सदोदारो निरञ्जनः दीनबन्धुर्दक्षहन्ता विरागो नीललोहितः सेव्यः साक्षीकृति नेता उदासीनः सतां गतिः माता पिता सखा भरता सकलाधिनिवारकः बहुरूपो वेदसारो विद्यानाथ शिवाय नः नरमित्रो नरवधिर निरविद्यो निरामयः मोक्षप्रदमिदं नाम्नां शम्भोरष्टोत्तरं शतम् ॐ श्रीकण्ठो वरदः शर्वम् आशुतोष उमापतिः दयानिधिर्महादेवो भवो भवहरो हरः मदनारिस्त्रिनयनः शङ्करः सुकविः शिवः विभुः प्रभुर्वृषरथो विवेके विशदो वशे ललाटाक्षः कालकालः शरण्यश्चन्द्रशेखरः पुरारातिः स्त्रितहितो देवदेवः सदाशिवः शान्तः उग्रः समः श्रेष्ठो भूतेशो भव्यविग्रहः परमेशः परानन्दः परिपूर्णः पदप्रदः मधुरो महितः शम्भुर गिरीशो गिरिशो मृडः अजः पिनाके प्रवरः प्रबलः प्रमथाधिपः मानदः पञ्चवदनो दशबाहुर्दिगम्बरः शूली कपाली सुमुखो मृगपाणिर्जटाधरः शाश्वतोऽतिमहास्वामी गिरिधन्वा गुरुत्तमः रुद्रो जयप्रदो जेता भुजगाभूषणो व्ययः पुराणः पुण्डरीकाक्ष प्रियः प्रणव उद्धवः कर्पूरगौरः सुतपाः सामतुष्टः प्रजापतिः महाव्रतः सुरमणिः सत्यसन्धो विनायकः अन्धकारातिरजितः सदोदारो निरञ्जनः दीनबन्धुर्दक्षहन्ता विरागो नीललोहितः सेव्यः साक्षीकृति नेता उदासीनः सतां गतिः माता पिता सखा भरता सकलाधिनिवारकः बहुरूपो वेदसारो विद्यानाथ शिवाय नः नरमित्रो नरवधिर निरविद्यो निरामयः मोक्षप्रदमिदं नाम्नां शम्भोरष्टोत्तरं शतम् ॐ श्रीकण्ठो वरदः शर्वम् आशुतोष उमापतिः दयानिधिर्महादेवो भवो भवहरो हरः मदनारिस्त्रिनयनः शङ्करः सुकविः शिवः विभुः प्रभुर्वृषरथो विवेके विशदो वशे ललाटाक्षः कालकालः शरण्यश्चन्द्रशेखरः पुरारातिः स्त्रितहितो देवदेवः सदाशिवः शान्तः उग्रः समः श्रेष्ठो भूतेशो भव्यविग्रहः परमेशः परानन्दः परिपूर्णः पदप्रदः मधुरो महितः शम्भुर गिरीशो गिरिशो मृडः अजः पिनाके प्रवरः प्रबलः प्रमथाधिपः मानदः पञ्चवदनो दशबाहुर्दिगम्बरः शूली कपाली सुमुखो मृगपाणिर्जटाधरः
शाश्वतोऽति महास्वामी गिरिधन्वा गुरुत्तमः रुद्रो जयप्रदो जेता भुजगाभूषणो व्ययः पुराणः पुण्डरीकाक्ष प्रियः प्रणव उद्धवः कर्पूरगौरः सुतपाः सामतुष्टः प्रजापतिः महाव्रतः सुरमणिः सत्यसन्धो विनायकः अन्धकारात्तिरजितः सदोदारो निरञ्जनः दीनबन्धुर्दक्षहन्ता विरागो नीललोहितः सेव्यः साक्षीकृतिनेता उदासीनः सतां गतिः माता पिता सखा भर्ता सकलाधिनिवारकः बहुरूपो वेदसारो विद्यानाथ शिवाय नमः नरमित्रो नरवधिर निरविद्यो निरामयः मोक्षप्रदमिदं नाम्नां शम्भोरष्टोत्तरं शतम् ॐ श्रीकण्ठो वरदः शर्वम् आशुतोष उमापतिः दयानिधिर्महादेवो भवो भवहरो हरः मदनारिस्त्रिनयनः शङ्करः सुकविः शिवः विभुः प्रभुर्वृषरथो विवेकी विशदो वशी ललाटाक्षः कालकालः शरण्यश्चन्द्रशेखरः पुरारातिः स्त्रितहितो देवदेवः सदाशिवः शान्तः उग्रः समः श्रेष्ठो भूतेशो भव्यविग्रहः परमेशः परानन्दः परिपूर्णः पदप्रदः मधुरो महितः शम्भुर गिरीशो गिरिशो मृडः अजः पिनाके प्रवरः प्रबलः प्रमथाधिपः मानदः पञ्चवदनो दशबाहुर्दिगम्बरः शूलीकपाली सुमुखो मृगपाणिर्जटाधरः शाश्वतोऽति महास्वामी गिरिधन्वा गुरुत्तमः रुद्रो जयप्रदो जेता भुजगाभूषणो व्ययः पुराणः पुण्डरीकाक्ष प्रियः प्रणव उद्धवः कर्पूरगौरः सुतपाः सामतुष्टः प्रजापतिः महाव्रतः सुरमणिः सत्यसन्धो विनायकः अन्धकारात्तिरजितः सदोदारो निरञ्जनः दीनबन्धुर्दक्षहन्ता विरागो नीललोहितः सेव्यः साक्षीकृतिनेता उदासीनः सतां गतिः माता पिता सखा भर्ता सकलाधिनिवारकः बहुरूपो वेदसारो विद्यानाथ शिवाय नमः नरमित्रो नरवधिर निरविद्यो निरामयः मोक्षप्रदमिदं नाम्नां शम्भोरष्टोत्तरं शतम् ॐ श्रीकण्ठो वरदः शर्वम् आशुतोष उमापतिः दयानिधिर्महादेवो भवो भवहरो हरः मदनारिस्त्रिनयनः शङ्करः सुकविः शिवः विभुः प्रभुर्वृषरथो विवेकी विशदो वशी ललाटाक्षः कालकालः शरण्यश्चन्द्रशेखरः पुरारातिः स्त्रितहितो देवदेवः सदाशिवः शान्तः उग्रः समः श्रेष्ठो भूतेशो भव्यविग्रहः परमेशः परानन्दः परिपूर्णः पदप्रदः मधुरो महितः शम्भुर गिरीशो गिरिशो मृडः अजः पिनाके प्रवरः प्रबलः प्रमथाधिपः मानदः पञ्चवदनो दशबाहुर्दिगम्बरः शूलीकपाली सुमुखो मृगपाणिर्जटाधरः शाश्वतोऽति महास्वामी गिरिधन्वा गुरुत्तमः रुद्रो जयप्रदो जेता भुजगाभूषणो व्ययः पुराणः पुण्डरीकाक्ष प्रियः प्रणव उद्धवः कर्पूरगौरः सुतपाः सामतुष्टः प्रजापतिः महाव्रतः सुरमणिः सत्यसन्धो विनायकः अन्धकारात्तिरजितः सदोदारो निरञ्जनः
दीनबन्धुर्दक्षहन्ता विरागो नीललोहितः सेव्यः साक्षी कृति नेता उदासीनः सतां गतिः माता पिता सखा भरता सकलाधिनिवारकः बहुरूपो वेदसारो विद्यानाथ शिवाय नः नरमित्रो नरवधिर निरविद्यो निरामयः मोक्षप्रदमिदं नाम्नां शम्भोरष्टोत्तरं शतम्। ॐ श्रीकण्ठो वरदः शर्वम् आशुतोष उमापतिः दयानिधिर्महादेवो भवो भवहरो हरः मदनारिस्त्रिनयनः शङ्करः सुकविः शिवः विभुः प्रभुर्वृषरथो विवेकी विशदो वशी ललाटाक्षः कालकालः शरण्यश्चन्द्रशेखरः पुरारातिः स्त्रितहितो देवदेवः सदाशिवः शान्तः उग्रः समः श्रेष्ठो भूतेशो भव्यविग्रहः परमेशः परानन्दः परिपूर्णः पदप्रदः मधुरो महितः शम्भुर गिरीशो गिरिशो मृडः अजः पिनाके प्रवरः प्रबलः प्रमथाधिपः मानदः पञ्चवदनो दशबाहुर्दिगम्बरः शूलीकपाली सुमुखो मृगपाणिर्जटाधरः शाश्वतोऽतिमहास्वामी गिरिधन्वा गुरुत्तमः रुद्रो जयप्रदो जेता भुजगाभूषणो व्ययः पुराणः पुण्डरीकाक्ष्यां प्रियः प्रणव उद्धवः कर्पूरगौरः सुतपाः सामतुष्टः प्रजापतिः महाव्रतः सुरमणिः सत्यसन्धो विनायकः अन्धकारात्तिरजितः सदोदारो निरञ्जनः दीनबन्धुर्दक्षहन्ता विरागो नीललोहितः सेव्यः साक्षी कृति नेता उदासीनः सतां गतिः माता पिता सखा भरता सकलाधिनिवारकः बहुरूपो वेदसारो विद्यानाथ शिवाय नः नरमित्रो नरवधिर निरविद्यो निरामयः मोक्षप्रदमिदं नाम्नां शम्भोरष्टोत्तरं शतम्। ॐ श्रीकण्ठो वरदः शर्वम् आशुतोष उमापतिः दयानिधिर्महादेवो भवो भवहरो हरः मदनारिस्त्रिनयनः शङ्करः सुकविः शिवः विभुः प्रभुर्वृषरथो विवेकी विशदो वशी ललाटाक्षः कालकालः शरण्यश्चन्द्रशेखरः पुरारातिः स्त्रितहितो देवदेवः सदाशिवः शान्तः उग्रः समः श्रेष्ठो भूतेशो भव्यविग्रहः परमेशः परानन्दः परिपूर्णः पदप्रदः मधुरो महितः शम्भुर गिरीशो गिरिशो मृडः अजः पिनाके प्रवरः प्रबलः प्रमथाधिपः मानदः पञ्चवदनो दशबाहुर्दिगम्बरः शूलीकपाली सुमुखो मृगपाणिर्जटाधरः शाश्वतोऽतिमहास्वामी गिरिधन्वा गुरुत्तमः रुद्रो जयप्रदो जेता भुजगाभूषणो व्ययः पुराणः पुण्डरीकाक्ष्यां प्रियः प्रणव उद्धवः कर्पूरगौरः सुतपाः सामतुष्टः प्रजापतिः महाव्रतः सुरमणिः सत्यसन्धो विनायकः अन्धकारात्तिरजितः सदोदारो निरञ्जनः दीनबन्धुर्दक्षहन्ता विरागो नीललोहितः सेव्यः साक्षी कृति नेता उदासीनः सतां गतिः माता पिता सखा भरता सकलाधिनिवारकः बहुरूपो वेदसारो विद्यानाथ शिवाय नः नरमित्रो नरवधिर निरविद्यो निरामयः मोक्षप्रदमिदं नाम्नां शम्भोरष्टोत्तरं शतम्।
ओम श्रीकंठो वरदः शर्व आशुतोष उमापतिः दयानिधिर्महादेवो भवो भवहरो हरः मदनारिस्त्रिनयनः शङ्करः सुकविः शिवः विभुः प्रभुर्वृषरथो विवेकी विशदो वशी ललाटाक्षः कालकालः शरण्यश्चन्द्रशेखरः पुरारातिः स्त्रितहितो देवदेवः सदाशिवः शान्तः उग्रः समः श्रेष्ठो भूतेशो भव्यविग्रहः परमेशः परानन्दः परिपूर्णः पदप्रदः मधुरो महितः शम्भुर गिरीशो गिरिशो मृडः अजः पिनाके प्रवरः प्रबलः प्रमथाधिपः मानदः पञ्चवदनो दशबाहुर्दिगम्बरः शूलीकपाली सुमुखो मृगपाणिर्जटाधरः शाश्वतोऽतिमहास्वामी गिरिधन्वा गुरुत्तमः रुद्रो जयप्रदो जेता भुजगाभूषणो व्ययः पुराणः पुण्डरीकाक्ष प्रियः प्रणव उद्धवः कर्पूरगौरः सुतपाः सामतुष्टः प्रजापतिः महाव्रतः सुरमणिः सत्यसन्धो विनायकः अन्धकारातिरजितः सदोदारो निरञ्जनः दीनबन्धुर्दक्षहन्ता विरागो नीललोहितः सेव्यः साक्षीकृति नेता उदासीनः सतां गतिः माता पिता सखा भरता सकलाधिनिवारकः बहुरूपो वेदसारो विद्यानाथ शिवाय नमः नरमित्रो नरवधिर निरविद्यो निरामयः मोक्षप्रदमिदं नाम्नां शम्भोरष्टोत्तरं शतम् ओम श्रीकंठो वरदः शर्व आशुतोष उमापतिः दयानिधिर्महादेवो भवो भवहरो हरः मदनारिस्त्रिनयनः शङ्करः सुकविः शिवः विभुः प्रभुर्वृषरथो विवेकी विशदो वशी ललाटाक्षः कालकालः शरण्यश्चन्द्रशेखरः पुरारातिः स्त्रितहितो देवदेवः सदाशिवः शान्तः उग्रः समः श्रेष्ठो भूतेशो भव्यविग्रहः परमेशः परानन्दः परिपूर्णः पदप्रदः मधुरो महितः शम्भुर गिरीशो गिरिशो मृडः अजः पिनाके प्रवरः प्रबलः प्रमथाधिपः मानदः पञ्चवदनो दशबाहुर्दिगम्बरः शूलीकपाली सुमुखो मृगपाणिर्जटाधरः शाश्वतोऽतिमहास्वामी गिरिधन्वा गुरुत्तमः रुद्रो जयप्रदो जेता भुजगाभूषणो व्ययः पुराणः पुण्डरीकाक्ष प्रियः प्रणव उद्धवः कर्पूरगौरः सुतपाः सामतुष्टः प्रजापतिः महाव्रतः सुरमणिः सत्यसन्धो विनायकः अन्धकारातिरजितः सदोदारो निरञ्जनः दीनबन्धुर्दक्षहन्ता विरागो नीललोहितः सेव्यः साक्षीकृति नेता उदासीनः सतां गतिः माता पिता सखा भरता सकलाधिनिवारकः बहुरूपो वेदसारो विद्यानाथ शिवाय नमः नरमित्रो नरवधिर निरविद्यो निरामयः मोक्षप्रदमिदं नाम्नां शम्भोरष्टोत्तरं शतम् ओम श्रीकंठो वरदः शर्व आशुतोष उमापतिः दयानिधिर्महादेवो भवो भवहरो हरः मदनारिस्त्रिनयनः शङ्करः सुकविः शिवः विभुः प्रभुर्वृषरथो विवेकी विशदो वशी ललाटाक्षः कालकालः शरण्यश्चन्द्रशेखरः पुरारातिः स्त्रितहितो देवदेवः सदाशिवः
शान्तः उग्रः समः श्रेष्ठो भूतेशो भव्यविग्रहः परमेशः परानन्दः परिपूर्णः पदप्रदः मधुरो महितः शम्भुर गिरीशो गिरिशो मृडः अजः पिनाके प्रवरः प्रबलः प्रमथाधिपः मानदः पञ्चवदनो दशबाहुर्दिगम्बरः शूली कपाली सुमुखो मृगपाणिर्जटाधरः शाश्वतोऽतिमहास्वामी गिरिधन्वा गुरुत्तमः रुद्रो जयप्रदो जेता भुजगाभूषणो व्ययः पुराणः पुण्डरीकाक्ष्यां प्रियः प्रणव उद्धवः कर्पूरगौरः सुतपाः सामतुष्टः प्रजापतिः महाव्रतः सुरमणिः सत्यसन्धो विनायकः अन्धकारात्तिरजितः सदोदारो निरञ्जनः दीनबन्धुर्दक्षहन्ता विरागो नीललोहितः सेव्यः साक्षीकृति नेता उदासीनः सतां गतिः माता पिता सखा भर्ता सकलाधिनिवारकः बहुरूपो वेदसारो विद्यानाथ शिवाय नः नरमित्रो नरवधिर निरविद्यो निरामयः मोक्षप्रदमिदं नाम्नां शम्भोरष्टोत्तरं शतम् ॐ श्रीकण्ठो वरदः शर्वम् आशुतोष उमापतिः दयानिधिर्महादेवो भवो भवहरो हरः मदनारिस्त्रिनयनः शङ्करः सुकविः शिवः विभुः प्रभुर्वृषरथो विवेके विशदो वशे ललाटाक्षः कालकालः शरण्यश्चन्द्रशेखरः पुरारातिः स्त्रितहितो देवदेवः सदाशिवः शान्तः उग्रः समः श्रेष्ठो भूतेशो भव्यविग्रहः परमेशः परानन्दः परिपूर्णः पदप्रदः मधुरो महितः शम्भुर गिरीशो गिरिशो मृडः अजः पिनाके प्रवरः प्रबलः प्रमथाधिपः मानदः पञ्चवदनो दशबाहुर्दिगम्बरः शूली कपाली सुमुखो मृगपाणिर्जटाधरः शाश्वतोऽतिमहास्वामी गिरिधन्वा गुरुत्तमः रुद्रो जयप्रदो जेता भुजगाभूषणो व्ययः पुराणः पुण्डरीकाक्ष्यां प्रियः प्रणव उद्धवः कर्पूरगौरः सुतपाः सामतुष्टः प्रजापतिः महाव्रतः सुरमणिः सत्यसन्धो विनायकः अन्धकारात्तिरजितः सदोदारो निरञ्जनः दीनबन्धुर्दक्षहन्ता विरागो नीललोहितः सेव्यः साक्षीकृति नेता उदासीनः सतां गतिः माता पिता सखा भर्ता सकलाधिनिवारकः बहुरूपो वेदसारो विद्यानाथ शिवाय नः नरमित्रो नरवधिर निरविद्यो निरामयः मोक्षप्रदमिदं नाम्नां शम्भोरष्टोत्तरं शतम् ॐ श्रीकण्ठो वरदः शर्वम् आशुतोष उमापतिः दयानिधिर्महादेवो भवो भवहरो हरः मदनारिस्त्रिनयनः शङ्करः सुकविः शिवः विभुः प्रभुर्वृषरथो विवेके विशदो वशे ललाटाक्षः कालकालः शरण्यश्चन्द्रशेखरः पुरारातिः स्त्रितहितो देवदेवः सदाशिवः शान्तः उग्रः समः श्रेष्ठो भूतेशो भव्यविग्रहः परमेशः परानन्दः परिपूर्णः पदप्रदः मधुरो महितः शम्भुर गिरीशो गिरिशो मृडः अजः पिनाके प्रवरः प्रबलः प्रमथाधिपः मानदः पञ्चवदनो दशबाहुर्दिगम्बरः शूली कपाली सुमुखो मृगपाणिर्जटाधरः शाश्वतोऽतिमहास्वामी
गिरिधन्वा गुरुत्तमः रुद्रो जयप्रदो जेता भुजगाभूषणो व्ययः पुराणः पुण्डरीकाक्ष प्रियः प्रणव उद्धवः कर्पूरगौरः सुतपाः सामतुष्टः प्रजापतिः महाव्रतः सुरमणिः सत्यसन्धो विनायकः अन्धकारात्तिरजितः सदोदारो निरञ्जनः दीनबन्धुर्दक्षहन्ता विरागो नीललोहितः सेव्यः साक्षीकृति नेता उदासीनः सतां गतिः माता पिता सखा भरता सकलाधिनिवारकः बहुरूपो वेदसारो विद्यानाथ शिवाय नः नरमित्रो नरवधिर निरविद्यो निरामयः मोक्षप्रदमिदं नाम्नां शम्भोरष्टोत्तरं शतम् ॐ श्रीकण्ठो वरदः शर्वम् आशुतोष उमापतिः दयानिधिर्महादेवो भवो भवहरो हरः मदनारिस्त्रिनयनः शङ्करः सुकविः शिवः विभुः प्रभुर्वृषरथो विवेकी विशदो वशी ललाटाक्षः कालकालः शरण्यश्चन्द्रशेखरः पुरारातिः स्त्रितहितो देवदेवः सदाशिवः शान्तः उग्रः समः श्रेष्ठो भूतेशो भव्यविग्रहः परमेशः परानन्दः परिपूर्णः पदप्रदः मधुरो महितः शम्भुर गिरीशो गिरिशो मृडः अजः पिनाके प्रवरः प्रबलः प्रमथाधिपः मानदः पञ्चवदनो दशबाहुर्दिगम्बरः शूली कपाली सुमुखो मृगपाणिर्जटाधरः शाश्वतोऽतिमहास्वामी गिरिधन्वा गुरुत्तमः रुद्रो जयप्रदो जेता भुजगाभूषणो व्ययः पुराणः पुण्डरीकाक्ष प्रियः प्रणव उद्धवः कर्पूरगौरः सुतपाः सामतुष्टः प्रजापतिः महाव्रतः सुरमणिः सत्यसन्धो विनायकः अन्धकारात्तिरजितः सदोदारो निरञ्जनः दीनबन्धुर्दक्षहन्ता विरागो नीललोहितः सेव्यः साक्षीकृति नेता उदासीनः सतां गतिः माता पिता सखा भरता सकलाधिनिवारकः बहुरूपो वेदसारो विद्यानाथ शिवाय नः नरमित्रो नरवधिर निरविद्यो निरामयः मोक्षप्रदमिदं नाम्नां शम्भोरष्टोत्तरं शतम् ॐ श्रीकण्ठो वरदः शर्वम् आशुतोष उमापतिः दयानिधिर्महादेवो भवो भवहरो हरः मदनारिस्त्रिनयनः शङ्करः सुकविः शिवः विभुः प्रभुर्वृषरथो विवेकी विशदो वशी ललाटाक्षः कालकालः शरण्यश्चन्द्रशेखरः पुरारातिः स्त्रितहितो देवदेवः सदाशिवः शान्तः उग्रः समः श्रेष्ठो भूतेशो भव्यविग्रहः परमेशः परानन्दः परिपूर्णः पदप्रदः मधुरो महितः शम्भुर गिरीशो गिरिशो मृडः अजः पिनाके प्रवरः प्रबलः प्रमथाधिपः मानदः पञ्चवदनो दशबाहुर्दिगम्बरः शूली कपाली सुमुखो मृगपाणिर्जटाधरः शाश्वतोऽतिमहास्वामी गिरिधन्वा गुरुत्तमः रुद्रो जयप्रदो जेता भुजगाभूषणो व्ययः पुराणः पुण्डरीकाक्ष प्रियः प्रणव उद्धवः कर्पूरगौरः सुतपाः सामतुष्टः प्रजापतिः महाव्रतः सुरमणिः सत्यसन्धो विनायकः अन्धकारात्तिरजितः सदोदारो निरञ्जनः दीनबन्धुर्दक्षहन्ता
विरागो नीललोहितः सेव्यः साक्षी कृति नेता उदासीनः सतां गतिः माता पिता सखा भरता सकलाधिनिवारकः बहुरूपो वेदसारो विद्यानाथ शिवाय नमः नरमित्रो नरवधिर निरविद्यो निरामयः मोक्षप्रदमिदं नाम्नां शम्भोरष्टोत्तरं शतम् ओम श्रीकंठो वरदः शर्व आशुतोष उमापतिः दयानिधिर्महादेवो भवो भवहरो हरः मदनारिस्त्रिनयनः शंकरः सुकविः शिवः विभुः प्रभुर्वृषरथो विवेकी विशदो वशी ललाटाक्षः कालकालः शरण्यश्चन्द्रशेखरः पुरारातिः श्रितहितो देवदेवः सदाशिवः शान्तः उग्रः समः श्रेष्ठो भूतेशो भव्यविग्रहः परमेशः परानन्दः परिपूर्णः पदप्रदः मधुरो महितः शम्भुर गिरीशो गिरिशो मृडः अजः पिनाके प्रवरः प्रबलः प्रमथाधिपः मानदः पञ्चवदनो दशबाहुर्दिगम्बरः शूली कपाली सुमुखो मृगपाणिर्जटाधरः शाश्वतोऽतिमहास्वामी गिरिधन्वा गुरुत्तमः रुद्रो जयप्रदो जेता भुजगाभूषणो व्ययः पुराणः पुण्डरीकाक्ष प्रियः प्रणव उद्धवः कर्पूरगौरः सुतपाः सामतुष्टः प्रजापतिः महाव्रतः सुरमणिः सत्यसन्धो विनायकः अन्धकारातिरजितः सदोदारो निरञ्जनः दीनबन्धुर्दक्षहन्ता विरागो नीललोहितः सेव्यः साक्षी कृति नेता उदासीनः सतां गतिः माता पिता सखा भरता सकलाधिनिवारकः बहुरूपो वेदसारो विद्यानाथ शिवाय नमः नरमित्रो नरवधिर निरविद्यो निरामयः मोक्षप्रदमिदं नाम्नां शम्भोरष्टोत्तरं शतम् ओम श्रीकंठो वरदः शर्व आशुतोष उमापतिः दयानिधिर्महादेवो भवो भवहरो हरः मदनारिस्त्रिनयनः शंकरः सुकविः शिवः विभुः प्रभुर्वृषरथो विवेकी विशदो वशी ललाटाक्षः कालकालः शरण्यश्चन्द्रशेखरः पुरारातिः श्रितहितो देवदेवः सदाशिवः शान्तः उग्रः समः श्रेष्ठो भूतेशो भव्यविग्रहः परमेशः परानन्दः परिपूर्णः पदप्रदः मधुरो महितः शम्भुर गिरीशो गिरिशो मृडः अजः पिनाके प्रवरः प्रबलः प्रमथाधिपः मानदः पञ्चवदनो दशबाहुर्दिगम्बरः शूली कपाली सुमुखो मृगपाणिर्जटाधरः शाश्वतोऽतिमहास्वामी गिरिधन्वा गुरुत्तमः रुद्रो जयप्रदो जेता भुजगाभूषणो व्ययः पुराणः पुण्डरीकाक्ष प्रियः प्रणव उद्धवः कर्पूरगौरः सुतपाः सामतुष्टः प्रजापतिः महाव्रतः सुरमणिः सत्यसन्धो विनायकः अन्धकारातिरजितः सदोदारो निरञ्जनः दीनबन्धुर्दक्षहन्ता विरागो नीललोहितः सेव्यः साक्षी कृति नेता उदासीनः सतां गतिः माता पिता सखा भरता सकलाधिनिवारकः बहुरूपो वेदसारो विद्यानाथ शिवाय नमः नरमित्रो नरवधिर निरविद्यो निरामयः मोक्षप्रदमिदं नाम्नां शम्भोरष्टोत्तरं शतम्
ओम श्रीकंठो वरदः शर्व आशुतोष उमापतिः दयानिधिर्महादेवो भवो भवहरो हरः मदनारिस्त्रिनयनः शङ्करः सुकविः शिवः विभुः प्रभुर्वृषरथो विवेकी विशदो वशी ललाटाक्षः कालकालः शरण्यश्चन्द्रशेखरः पुरारातिः स्त्रितहितो देवदेवः सदाशिवः शान्तः उग्रः समः श्रेष्ठो भूतेशो भव्यविग्रहः परमेशः परानन्दः परिपूर्णः पदप्रदः मधुरो महितः शम्भुर गिरीशो गिरिशो मृडः अजः पिनाके प्रवरः प्रबलः प्रमथाधिपः मानदः पञ्चवदनो दशबाहुर्दिगम्बरः शूलीकपाली सुमुखो मृगपाणिर्जटाधरः शाश्वतोऽतिमहास्वामी गिरिधन्वा गुरुत्तमः रुद्रो जयप्रदो जेता भुजगाभूषणो व्ययः पुराणः पुण्डरीकाक्ष प्रियः प्रणव उद्धवः कर्पूरगौरः सुतपाः सामतुष्टः प्रजापतिः महाव्रतः सुरमणिः सत्यसन्धो विनायकः अन्धकारातिरजितः सदोदारो निरञ्जनः दीनबन्धुर्दक्षहन्ता विरागो नीललोहितः सेव्यः साक्षीकृति नेता उदासीनः सतां गतिः माता पिता सखा भर्ता सकलाधिनिवारकः बहुरूपो वेदसारो विद्यानाथ शिवाय नमः नरमित्रो नरवधिर निरविद्यो निरामयः मोक्षप्रदमिदं नाम्नां शम्भोरष्टोत्तरं शतम्